अपवित्रपवित्रो वा सर्वावस्थान् गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं स बाह्यान्तःशुचिः। पुण्डरीकाक्ष पुण्डरीकाक्ष पुण्डरीकाक्षाय नमः। आदिदेवन् नमस्तुभ्यं प्रसीदे मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्तास्वरदमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवन्तं सूर्यं प्रणमाम्यहं। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवन्तं सूर्यं प्रणमाम्यहं। त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवन्तं सूर्यं प्रणमाम्यहं। बृंहितं तेजसं पुञ्जं वायुराकाशमेव च प्रभुत्वं सर्वलोकानां तं सूर्यं प्रणमाम्यहं। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवन्तं तं सूर्यं प्रणमाम्यहं। विश्वेशं विश्वकर्तारं महातेजःप्रदीपनं महापापहरं देवन्तं सूर्यं प्रणमाम्यहं। श्रीविष्णुजगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवन्तं सूर्यं प्रणमाम्यहं। सूर्याष्टकं पठे नित्यं ग्रहपीडाप्रणाशनम्। अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। अमिषं मधुपानं च यः करोति रवेर्दिनेन सप्तजन्म भवेद्रोगजन्मजन्मदरिद्रता। स्त्रीतैलमधुमांसानि यत्यजन्ति रवेर्दिनेन व्याधिशोकदारिद्र्यं सूर्यलोकं च गच्छति। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव। सूर्यदेवाय नमोऽस्तु ते। प्लीज़ like and subscribe my channel.